श्रीगुरुभ्यो नमः। सभायाम् उपस्थितान् सभाध्यक्षान्, आदरणीयाः आचार्याः, अन्याः सज्जनाः, सर्वान् प्रति सादरं नमस्करोमि। मम नाम सहना वैखरिजी। अद्य अहं भागवतसारोद्धार ब्रह्मोपदेशप्रकरणस्य प्रथमश्लोकः स्वीकृत्य यथाशक्ति किञ्चित् अनुवादं कर्तुं प्रयत्नं करोमि। जन्माद्यस्य यतोऽन्वयात् इतरतश्च अर्थेषु अभिज्ञस्वरात् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजोवारि मृदां यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। अन्वयः यस्मात् अस्य जगतः जन्मादिकं भवति यः अन्वयात् इतरतश्च अर्थेषु अभिज्ञः अस्ति यः स्वराट् अस्ति यः आदिकवये ब्रह्म तेन हृदा ब्रह्म तेने यत्र तेजोवारि मृदां यथा विनिमयः त्रिसर्गो मृषा अस्ति यः स्वेन धाम्ना सदा निरस्तकुहकः अस्ति तं परमात्मनं सत्यं परम् इति धीमहि चिन्तयामः ध्यायामः। जगतः स्वरूपविषये बहवः आचार्याः व्याख्यानं कृतवन्तः। ते स्वरीत्या स्वसिद्धान्तानुसारं भिन्न भिन्न अभिप्रायान् ते प्रदत्तवन्तः उक्तवन्तः। अयं जगत् दृश्यते, इदं जगत् दृश्यते, यत् दृश्यते तत् जगत् सत्यं वा मायया कल्पितं वा? यत् दृश्यते तत् केवलं ब्रह्मणः शरीरं वा तस्मात् भिन्नं वा? केचन वदन्ति अयं तु केवलं जगत् विवर्तः इति। विवर्तः वा सत् वा असत् वा अनिर्वचनीयं वा इदं जगत् केवलं ईश्वर अनपेक्षया प्रकृतिपरिणामः वा प्रकृतिपरिणामजन्यः वा शून्यं वा क्षणिकं वा इति प्रश्नाः भवन्ति। अस्मिन् जगतः विषये भारतीयपरम्परायां दर्शनशास्त्रेषु महत्त्वपूर्णनिर्णयः आवश्यकः, तद् आवश्यकता अस्ति। स्वरूपनिर्णयः अत्यन्तं महत्त्वपूर्णविषयः अत्र अस्ति। अतः अस्माकं सिद्धान्ते आचार्यः एवं प्रतिपादयति। सिद्धान्तः एवम् अस्ति, जगत् सत्यं ईश्वरात् भिन्नं ईश्वराधीनं परतन्त्रम् इति। अत्र जगत् अस्ति, अहमस्मि, भवन्तः अपि सन्ति, अनुभवम् अस्ति, सुखदुःखयोः अनुभवः अपि अस्ति। परन्तु यदि यत् जगत् सर्वैः समानरूपेण अनुभूयते तत् मिथ्या वा माया भवितुं न शक्नोति। अतः अयं श्लोकः जन्मादिति जगतः विषये एव प्रारम्भं भवति। जन्मादि इति शब्दः परमात्मनः अष्टकर्तृत्वं सूचयति। दृष्टि स्थिति लय नियमन ज्ञान अज्ञान बन्ध मोक्षाश्च इति परमात्मनः अष्टकर्तृत्वं सूचयति। यत् इति पदः यस्मात् इति पदं कर्तृत्वं सूचयति। अस्य इति जगतः कर्तृत्वम् इदानीं वयं चिन्तितवन्तः जगतः विषये। जगत्कर्ता आवश्यकः वा न आवश्यकः यदि चिन्तयामः चेत् घटः अस्ति, चेतन कुम्भारः अस्ति, मृत्तिका अस्ति। घटः कुम्भकार मृत्तिका साधनः, न केवलं अचेतन मृत्तिका साधनः। तथा एव जगदपि चेतन भगवत् साधनम्, सर्वज्ञ भगवत् साधनम् जगत्।
अनन्तरं यदि वयं अग्रे गच्छामः चेत् अन्वयात् इतरतः अन्वयात् इति शब्दः नियमं दर्शयति इतरतः इति शब्दः नियन्तारं दर्शयति अत्र कार्यकारणयोः भेदः अपि स्पष्टतया द्रष्टुं शक्यते अर्थेषु अभिज्ञः इति स्वीकृत्य अर्थेषु अभिज्ञः इत्युक्ते सर्ववस्तुविषयेषु सर्वज्ञः परमात्मा इति केचन वदन्ति पूर्वपक्षिणः वदन्ति जगत् न सत् असत् मिथ्या इति अविद्यया या अज्ञानात् आच्छादित ब्रह्म इति परन्तु टीकाचार्यः वदति अज्ञानात् वा अविद्यया उत्पन्नः वस्तु कदापि नियमयुक्तं भवितुं न शक्नोति टीकाचार्यः अपि वदति तत्र अनन्तरं स्वराट् इति स्वतन्त्रः यदि वयं जन्माद्यस्य यतोऽन्वयात् इतरतश्च अर्थेषु अभिज्ञस्वराट् इति वचने अन्वयः अज्ञानं बाधते इतरतः अभेदं बाधते इतरतः इति पदम् अभिज्ञस्वराट् च अविद्यां बाधते तेने ब्रह्म हृदा आदिकवये मुह्यन्ति यं सूरयः अनन्तरं आदिकवये चतुर्मुखाय हृदा अन्तःप्रेरणया ब्रह्म वेदज्ञानं तेने प्रकाशितवान् इति सृष्टेः आदौ स ब्रह्म कस्यचित् शिष्यः न तत्र ग्रन्थः न परम्परा न ब्रह्मोपदेशमपि न केवलम् ईश्वरप्रसादेन एव अन्तःप्रेरणया परमात्मा वेदज्ञानं चतुर्मुखाय प्रकाशितवान् इति तर्हि तस्य ज्ञानम् ईश्वरप्रदत्तम् एव ईश्वरप्रसादेन एव इति सिद्धम् अत्र अनन्तरं मुह्यन्ति यं सूरयः यस्मिन् सूरयः अपि मुह्यन्ति मोहं यान्ति सूरयः इत्युक्ते अत्र विद्वांसः महान्तः देवाः इत्यादयः मोहं यान्ति मोह इति पदेन जीव जड परमात्मना अभेदचिन्तनं जगत् विवर्त इति चिन्तनं अभेदे भेदचिन्तनं भेदे अभेदचिन्तनं केवलं तर्केण एव ईश्वरसिद्धिः इति चिन्तनम् अत्र अयं वाक्यः इदं वाक्यं तर्कविरोधिनः परन्तु केवल तर्केण एव ईश्वरसिद्धिः प्राप्तुं शक्यते इति अत्र न सम्भवति न सम्भवम् इति अत्र भावः अनन्तरं तेजोवारि मृदां यथा विनिमय निसर्गो वृषा तेजः अग्नितत्त्वः अनन्तरं जलतत्त्वः पृथ्वीतत्त्वः यथा परस्परविनिमयं परिवर्तनं पृथ्वीतत्त्वं परस्परविनिमयं परिवर्तनं द्रष्टुं शक्यते तथा एव त्रिसर्गः त्रिविधा सृष्टिः परमात्मना त्रिविधा सृष्टिः दृश्यते तदपि सत्यम् अमृषा न मिथ्या इति अत्र भावः उदाहरणं घटः अस्ति किञ्चित् काले तिष्ठति अनन्तरं नश्यति तथा एव अन्यदेकं दृष्टान्तः बीजमस्ति अंकुरः जायते अंकुरः वर्धते वृक्षः अपि भवति अनन्तरं वृक्षः नश्यति तथा तत् सर्वं द्रष्टुं शक्यते तथा एव विविधा सृष्टिः अमृषा न अनन्तरं धाम्ना स्वेन सदा निरस्ततोकं सत्यं परं धीमहि परमात्मा स्वप्रभावेन एव निरस्तकुहकः अस्ति कुहकं निरसति इति भावः यथा सूर्यप्रकाशे अन्धकारस्य अवकाशः एव न भवति तथा एव परमात्मनि कुहकस्य अवकाशः कुत्रापि न जायते सदा इत्युक्ते सर्वदा भूतकाले वर्तमानकाले भविष्यत्काले अपि इति चिन्तनं
सः परमात्मा सत्यं सः सर्वोत्कृष्टः तं ध्यायामः इति अत्र भावः। यथा श्रुतिवाक्यः अपि अस्ति आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदम् एकं सुनिष्पन्नं ध्येयो नारायणस्य इति अत्र अन्वयः भवति। सर्ववस्तुविषयेषु यदा आलोचनं कृत्वा यदि वयं चिन्तयामः चेत् तत् ध्यानवस्तु ध्यानयोग्यवस्तु नारायण एव इति अत्र भावः। अन्ते यदि अहं समाहारं करोमि इति चिन्तयामः चेत् अस्माकं सिद्धान्तस्य सिद्धान्तः एवम् अस्ति। हरिः परतरः सत्यं जगत्तत्त्वतः भिन्नो जीवगणः हरेः अनुचराः जगत् सत्यं ईश्वराधीनं भिन्नं ईश्वरात् भिन्नं परतन्त्रं ईश्वर प्रसादेन एव मोक्ष साध्यम् इति सिद्धान्तः। प्रदत्तम् उत्तरं प्रति अहं धन्यवादं सूचयामि। दोषाः सन्ति क्षम्यताम्। आशीर्वादः।